पेम्मराजु आं सा अस्ति उत्तमम् उत्तमम् शैलजा पेम्मराजु महोदय अस्ति वा? ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः। नमस्ते सर्वेभ्यः। तर्हि हास्यकणिकायाः भाषान्तराणि अपि अहं दृष्टवान्। सर्वैः उत्तमतया लिखितमस्ति। तस्य परिष्करणं यदि चिन्तयन्ति चेत् अवश्यं करोमि, नो चेत् तत्र प्राधान्येन सर्वं सुलभमेव दृश्यते। उत्तमतया कृतं सर्वैः। तर्हि यदि सर्वे चिन्तयन्ति चेत् एतादृशमेव अग्रे अपि कर्तुं शक्नुमः। कश्चन प्रेषयतु कस्य भाषान्तरम् इति, अन्ये एकस्मिन् एव समये तस्य भाषान्तरं कृत्वा प्रेषयन्तु। अस्तु It is a very good exercise. तथैव so maybe you can send every week one Hindi joke and others can translate or in English. It will only have force if you go behind it. If you direct everybody, then it will happen. Otherwise, it doesn't happen. महोदय सप्ताहे किञ्चित् कठिनम् अस्ति, परन्तु सप्ताहान्ते प्रायः कर्तुं शक्नुमः महोदय। सत्यं, रविवासरे मध्याह्नपर्यन्तमपि कर्तुं शक्नुमः। सत्यम्। अस्तु, तर्हि अहमेव प्रेषयामि किञ्चित् परिच्छेदम् अहमेव प्रेषयामि। यदि कस्यचित् किञ्चित् अस्ति विवक्षा अस्ति एतस्यैव कुर्मः इति अस्ति चेत् मां प्रेषयतु, नो चेत् अहमेव प्रेषयामि। अस्तु, अग्रे सरे मम। महोदय, अहं न श्रुतवती पूर्वं भवान् किम् उक्तवान्? कः विषयः? अस्य अनुवादनस्य उपयोगः अस्ति तस्य एतस्य इति सर्वेषां चिन्तनमस्ति। तर्हि अग्रे गत्वा किं कुर्मः इति प्रश्नः उदितः। तस्य विषये चिन्तनमस्ति यत् सर्वेषां कृते रविवारमध्याह्नपर्यन्तं यदि अवकाशः प्राप्स्यते चेत् सौकर्यं भवति इति। तर्हि तथैव कुर्मः, सर्वे एकस्मिन् एव समये एव तत्र स्थापयन्तु। इदानीं पर्यन्तं यत् कृतमस्ति सर्वम् उत्तमम् अस्ति। तत्र सर्वेषां बहु उत्तमम् अनुवादनं। तर्हि तत्र केचन दोषाः सन्ति, अहं परिष्करोमि। अस्तु, कस्य क्रमः अग्रे? युबि महोदय करोति वा? युबि महोदय एव करोतु। तस्मात् पूर्वम् एकमेव वाक्यमस्ति, प्रायः स्मिता महोदय कृतवती महोदय। भवती उत्तमम्, आगतवती वा? अस्तु, तर्हि कृपया शेर् करोतु। अस्तु महोदय। धन्यवादः। अन्यत् एका प्रार्थना अस्ति, सर्वे अत्र संक्षेपरामायण डाक् मध्ये स्थापयति चेत् वरम् एव, एकस्मिन् स्थले एव सङ्ग्रहणं भवति। दृश्यते वा महोदय? अस्तु, दृश्यते। एतत् 19 श्लोकस्य प्रथम पादः, प्रथमा अपि द्वितीया। धनतेन समस्त्यागे सत्ये धर्म इवापरः इति भवति। तत्र धनदेन समः त्यागे सत्ये धर्मः इव अपरः इति पदच्छेदः। अनन्तरं एतत्तु विभक्ति लिङ्गः तद्विषयम् अस्ति। सर्वं करोमि वा एतत्? आमां करोतु, एकवारं वदतु महोदय। अस्तु महोदय। धनदेन इति अकारान्तः पुल्लिङ्गः, तृतीया विभक्ति एकवचनान्तं पदं धनद शब्दः।
समः इति समशब्दः अकारान्त पुल्लिङ्ग प्रथमा एकवचनं। त्यागे इति त्यागशब्दः अकारान्त पुल्लिङ्ग सप्तमी विभक्ति एकवचनान्तं पदं। सत्ये सत्य शब्दः अकारान्त नपुंसकलिङ्ग सप्तमी विभक्ति एकवचनान्तं पदं। धर्मः धर्मशब्दः अकारान्त पुल्लिङ्ग प्रथमा एकवचनान्तपदम्। इव इति अव्ययम्। अपरः अपरशब्दः अकारान्त पुल्लिङ्ग प्रथमा एकवचनान्तं पदम्। उत्तमम्। आकाङ्क्षा अत्र पुनः सः रामः कीदृशः अस्ति इति प्रश्नः भवति। अत्र धनदेन समः इति उत्तरं भवति। कस्मिन् विषये इत्युक्ते त्यागे। पुनः सः कीदृशः अपरः धर्मः इव। कस्मिन् विषये इत्युक्ते सत्ये। अन्वयः 18 19 च योजनं कृत्वा भवति। सः रामः वीर्ये विष्णुना सदृशः, सोमवत् प्रियदर्शनः, क्रोधे कालाग्निसदृशः, क्षमया पृथिवीसमः, त्यागे धनदेन समः, सत्ये अपरः धर्मः इव च अस्ति। भावार्थः धनदेन इत्युक्ते कुबेरेण, समः इत्युक्ते समानः, सत्ये इत्युक्ते सत्यवचने, अपरः इत्युक्ते अन्यः, धर्मः इत्युक्ते धर्मदेवः। यमः इति भवति वा महोदय? धर्मदेवः यमः समानेव। अस्तु। इव इत्युक्ते सदृशः। भावार्थः सम्पूर्णरीत्या सः रामः शौर्ये नारायणसमानः, चन्द्रः इव रमणीयः, कोपे प्रलयाग्निसमानः, मर्षणे भूमिवत्, दाने कुबेरेण समानः, सत्यवचने अन्यः धर्मदेवः सदृशः च अस्ति। सन्धिविषये समस्त्यागे इति विसर्गसन्धिः सकारः भवति। सूत्राणि ससजुषोरुः खरवसानयोर्विसर्जनीयः, अनन्तरं वाशरि। महोदय, एक प्रश्न अस्ति। सकार संधि यत्र कुत्रापि। महोदय एकनिमिषं। स्मिता महोदय, अत्र वाशरि इत्यस्य प्रसक्तिः अस्ति वा? वाशरि आगच्छति महोदय। कथं? आप्शन् अस्ति किल, किन्तु कस्मिन् कुत्र समस्त्यागे वा कुत्र दर्शयति भवती? अत्र आम्, समस्त्यागे। तर्हि वाशरि इत्र शरि खलु, शर् प्रत्याहारे के वर्णाः? श न आगच्छति, नास्ति अत्र। विसर्जनीयस्य सः भवति। विसर्जनीयस्य सः भवति, सत्यं। तस्मादनन्तरं किमपि अस्ति? नास्ति, नास्ति। स्तोहोश्च न भवितुमर्हति वा? आं भवति महोदय। ट्रिक् क्वश्चन् अस्ति। एकनिमिषं पश्यामि। न भवति महोदय, विसर्जनीयस्य सः एव भवति। द्वयोः स्थानयोः स्तोः इत्यत्र ये वर्णाः तेषु एव वर्णौ। अस्तु, उत्तमम्। युवि महोदयस्य कः प्रश्नः? मम प्रश्नः अस्ति, यत्र कुत्रापि सकारसन्धि दृश्यते तत् कथं वयं त्रीणि सूत्राणि वदामः? कानि त्रीणि महोदय?
ससुजुषुरु विसर्जनीय खरवसानयोः। मम प्रश्नः एवमस्ति, यदा वयं एकसूत्रं उक्तं विसर्जनीयस्य सः, तत्तु सम्पूर्णसूत्रम् अस्ति, अनुवृत्त्या सहित पदस्य विसर्जनीयस्य सः खरी संहितायां। So then why it is necessary to repeat the other earlier two? आमामां, तत्र उत्तमः प्रश्नः। तर्हि विसर्गसन्धिविषये एषः विशेषः अस्ति। तत्र प्रथमं सोपानम् अस्ति, प्रथमपदस्य यत् मूलरूपम् अस्ति तस्मात् एव आरम्भं करणीयम्। अत्र यद्यपि वाक्यस्तरे समः इति दृश्यते, तर्हि विसर्गसन्धि अवसरे इति अस्माभिः विसर्गः न दर्शनीयः। समः इत्यस्य मूलरूपं किम् अस्ति इति चिन्तयित्वा एव अग्रिमं कार्यं। विसर्गसन्धिविषये एव एषः विशेषः। किमर्थम् इत्युक्ते अन्यत्र यदि तावत् नास्ति तर्हि अन्यत्र दोषः भवति। यथा रेफो यत्र भवति खलु, रेफो यत्र अस्ति तत्र विसर्जनीयस्य रेफो इति कुत्रापि उक्तं नास्ति। अतः यदि वयं वदामः ससुजुषुरु फर्स्ट टाइम, आम् सत्यं, तदेव समीचीनम्। Once we say that, then it is only sufficient to say विसर्जनीयस्य स। यत्र रेफः भवति तत्र तदपि न भवति खलु। रेफस्य उदाहरणं यदि द्रक्ष्यामः, भक्तिरिव, भक्तिः इव इति चिन्तयतु। भक्तिः इव उदाहरणं स्पष्टं वा? भक्तिः इव, अत्र किं भवति? प्रथमं सोपानं भक्तिस् इव। स्पष्टमस्ति वा? तत्र अत्र लिखामि महोदय। सुप्रत्यय, सुप्रत्ययान्ते। सत्यं सत्यम्, एकवारम् अत्र लिखामि। भवत्याः विश्लेषणं समाप्तं वा? नो चेत् इतोपि अस्ति महोदय। करोतु करोतु कृपया, तस्मादनन्तरं तस्य प्रश्नस्य समाधानं कुर्मः। आम्, अग्रे गच्छतु। आम्, अनन्तरम् अत्र धर्म इव इत्यत्र धर्मः प्लस् इव विसर्गसन्धिः, विसर्गस्य लोपः भवति। ससजुषोः रुः भो भगो अगो अपूर्वस्य योषि, अनन्तरं लोपः शाकल्यस्य। अनन्तरम् इवापरः इत्यत्र सवर्णदीर्घसन्धिः, अकः सवर्णे दीर्घः इति सूत्रम्। उत्तमम्। अनन्तरं समासः किमपि नास्ति तत्र, छन्दस् विषये अनुष्टुप् छन्दः एव। समासः नास्ति वा अत्र कुत्रापि? न महोदय। धनदेन समस्त्यागे सत्यधर्म इवापर। आमाम्, उत्तमं, बहु उत्तमं। सर्वेषां कार्यं बहु झटिति भवति। उत्तमं। तर्हि अत्र एकनिमिषं स्क्रीन् शेर् कृत्वा अहं दर्शयामि। तत्र मम स्क्रीन् दृश्यते वा न वा इति वदतु कोऽपि। दृश्यते महोदय। दृश्यते वा? उत्तमं। तर्हि अत्र उदाहरणं द्रक्ष्यामः कश्चन। अत्र किमुक्तम् उदाहरणमहं भक्तिः इव, भक्ति एव इव किमपि भवतु इव। अत्र कथं कुर्मः? प्रथमं सोपानं किं भवति युबि महोदय? भक्तिस् खलु। किमर्थं भक्तिस्? तर्हि तत्र सु प्रत्ययः अस्ति। भक्ति इति प्रातिपदिकम्, अनन्तरं सु इति प्रत्ययः आगच्छति। इति आगत्य अत्र भक्तिस् इति भवति प्रथमे सोपाने। इव इति अस्माकं प्रथमसोपानम्। अत्र एतस्मिन् सोपाने एव किं भवति? ससजुषोः रुः इति सूत्रं कार्यं करोति। अस्तु, ससजुषो रुः। यद्यपि अत्र ससजुषोः रुः अस्ति, तस्मात् तस्यापि अत्र लोपः जातः। तर्हि एतेन किं भवति?
भक्तिर् इव हा इव भवति। अत्र केवलं वर्णमेलनं। स्पष्टं? तर्हि अत्र पश्यतु, विसर्गस्य स्थाने रेफः इति कुत्रापि नास्ति। अत्र यः रकारः रेफः आगतः सः रकारः न तु विसर्गस्य स्थाने, किन्तु अत्र यः सकारः तस्य स्थाने आगतः। एषः सकारः सुप्रत्ययः अस्ति, तस्मात् कारणात्। अस्तु महोदय, my question is this: if we start with the first sasujusho root, if we start with that to go to sakar sandhi, then why is it not correct to say visarjaniyasya sah after that? After that इत्युक्ते यदि सः तदेव उदाहरणं द्रक्ष्यामः। स्मिता महोदयायाः उदाहरणं किम् आसीत्? कृपया एकवारं वदतु। समः तस्य इति किमपि आसीत् खलु? किमस्ति उदाहरणं? स्मिता महोदय वदतु एकवारं। आम् महोदय, एकनिमिषं। समः त्यागे, चिन्ता मास्तु, समः त्यागे इति अस्ति खलु? समः त्यागे, हा, तर्हि अत्र किं भवति? समस् त्यागे ससुजुषोः रुः इत्यनेन समर्त्यागे। हा, तर्हि अत्र खरवसानः। I can skip that. I can say visarjaniyasya sah from here. कथं विसर्जनीयस्य सः किं वदति? वदति पदस्य विसर्जनीयस्य सह खरी संहितायां with अनुमति. It brings the khari in there, right? अस्तु, तर्हि एतत् किं वदति? खरी परे सकारादेशः कस्य स्थाने? विसर्जनीयस्य स्थाने खलु? ओके ओके। हा, तर्हि अत्र विसर्जनीय कथम् आगतः? खरवसानयोः विसर्जनीय एतेन अत्र आरम्भे विसर्जनीयः आगतः। Got it. समः त्यागे इति अस्ति चेदेव एतस्य सूत्रस्य प्रसक्तिः। इदानीं पुनरेकवारं समस्त्यागे भवति। धन्यवादः। तस्मात् तदनन्तरं तु केवलं वर्णमेलनम्। अस्तु, उत्तमम्। अस्तु, तर्हि अग्रे भवतः एव क्रमः। भवान् एव कृपया स्क्रीन् शेर् करोतु। उत्तमं, दृश्यते महोदय। दृश्यते। आम्। श्लोकम् अस्ति। महोदय, ज़ूम् किञ्चित् अधिकं कर्तुं शक्नोति वा? 150%। ओके। सम्यक् अस्ति? आं महोदय, धन्यवादः। तमेव गुणसम्पन्नं रामं सत्यप्रकारमं ज्येष्ठं श्रेष्ठगुणैर्युक्तं प्रियं दशरथसुतं प्रकृतीनां हितैर्युक्तं प्रकृतिप्रियकाम्यया यौराज्येन संयुक्तं ऐच्छत् प्रीत्या महीपतिः। बहु उत्तमं गीतं महोदय, बहु उत्तमतया गीतं। ट्राई करोमि। बहु उत्तमम्। पदच्छेद अस्ति। तम एवं गुणसम्पन्नं रामं सत्यप्रकारमं ज्येष्ठं श्रेष्ठगुणैः युक्तं प्रियं दशरथः सुतं प्रकृतीनां हितैर्युक्तं प्रकृतिप्रियकाम्यया यौराज्येन संयुक्तम् ऐच्छत् प्रीत्या महीपतिः।
इति तु तत्र उच्चारणार्थे यौवराज्येन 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 सर्वेषां स्पष्टोच्चारणं भवतु। अस्तु अस्तु। अत्र पदपरिचय अस्ति, तं सर्वनाम अस्ति, तद् प्रातिपदिकं, पुल्लिङ्ग् द्वितीया एकवचन एवं अव्ययम् अस्ति, गुणसम्पन्नं प्रातिपदिकम् अस्ति, गुणसम्पन्न समस्तम्, अकारान्त पदं पुल्लिङ्ग् द्वितीया एकवचन, रामं राम प्रातिपदिकम्, अकारान्त पुल्लिङ्ग् द्वितीया एकवचन। महोदय आम्, एवं गुणसम्पन्नं समस्तपदं वा? यथा एकप्रियदर्शनः वा एव प्रियदर्शनः आसीत्। तावदेव। अत्र एवं गुणसम्पन्नम् इति समस्तपदं चिन्तयामः। एवम् इत्यस्य अन्वयः अन्यत्र कुत्रापि न भवति। गुणसम्पन्नं कैः गुणैः सम्पन्नः? पूर्वस्मिन् श्लोके बहवः गुणाः तत्र विद्यमानाः खलु। सत्ये शौर्ये एतादृश अन्य विभिन्नेषु विषयेषु कीदृशः रामः इति उक्तमस्ति पूर्वस्मिन् श्लोके, पूर्वेषु श्लोकेषु। तर्हि एवं गुणसम्पन्नमिति तस्य परिणतिः। एवं गुणसम्पन्नमिति समस्तपदम्। परन्तु अत्र द्वयोः पदोः न योजितम्। एवम् इत्युक्ते because evam and gunsampannam are separated in the shloka, right? There is a gap there. कुत्र श्लोके यत्र लिखितम् अस्ति तत्र वा? आम्, श्लोके सेपरेट् भिन्नं लिखितम्। अस्तु। तर्हि तत्र लेखन भेदः वक्तुं शक्नुमः। मम पुरतः यत् अस्ति तत्र तमेवं गुणसम्पन्नम् इति एकमेव शब्दः लिखितम् अस्ति। तमेवं गुणसम्पन्नम् इति एकमेव शब्दः। तर्हि तत्र तम् इति तु पृथक्तया वक्तुं शक्नुमः, तत्र केवलं वर्णमेलनं। तर्हि तम् एवं गुणसम्पन्नम् इति द्वितीयं पदम्। Okay, because in this translation that we got from Shailija, जालपुटे तथा नास्ति वा? अस्तु। Yeah, it's a different. अस्तु। Okay, I'll fix it later on. Okay. Yuktam Pratipadikam Yukta Akarant again, pulling Dvitiya Ekvachan. All of these are Dvitiya. Priyam, Priya, Akarant pulling Dvitiya Ekvachan. Dashratha, Dashratha, Akarant pulling Prathama Ekvachan. Sutam, Akarant pulling Dvitiya Ekvachan. Prakriti naam Pratipadikam asti Prakriti. इकारंत पदम स्त्रीलिंग षष्ठी बहुवचन। हितैहि हित अकारांत नपुंसक पदम तृतीया बहुवचन। प्रकृति प्रिय काम्यया समस्तम पदम प्रातिपदिकम अस्ति प्रकृति प्रिय काम्या स्त्रीलिंग तृतीया एकवचन। उत्तमम्। काम्या काम्यया इति तृतीया। तृतीया एकवचन। अस्तु। यौवराज्येन, यौवराज्येन, यौवराज्य अकारांत नपुंसकलिंग तृतीया एकवचन। प्रीत्या प्रीति प्रातिपदिका इकारांत स्त्रीलिंग तृतीया एकवचन। महीपति ही महीपति समस्तम इकारांत पुल्लिंग प्रथमा एकवचन। अतः एक क्रियापद अस्ति ऐच्छत् धातुः इष्। उत्तमम्। बहुकालात् अनन्तरं क्रियापदम् आगतम्। सत्यं।
कर्तरी प्रयोग लंग लकार प्रथम पुरुष एक वचन। कर्तरी प्रयोग लंग लकार प्रथम पुरुष एक वचन। उत्तमम्। एक प्रत्यय अपि अस्ति संयोक्तुं, तुमुल प्रत्यय अस्ति सम उपसर्ग युक्त युज धातुः तस्य तुमुल प्रत्यय संयोक्तुं। बहु उत्तमम्। पदार्थ तो एवं सरल एव। गुणसम्पन्नं गुणेषु पूरितं सत्य प्रकारमं सत्यं शौर्यं च ज्येष्ठम् अग्रजं श्रेष्ठ गुणैः उत्तम गुणैः युक्तं संपन्नं प्रियं सुहृदं सुतं पुत्रं प्रकृतीनां प्रजानां हितैः लाभैः प्रकृति प्रिय काम्यया प्रजानां हितस्य प्रयोजनेन प्रजानां हितस्य प्रयोजनेन। बहु उत्तमम्। तर्हि बहु उत्तमतया कृतमस्ति। यत्र मूलशब्दस्य यद् रूपं वचन विभक्ति अस्ति तदनुगुणमेव पर्यायपदस्य अपि रूपम्। उत्तमम्। यौराज्येन राजासनस्य अधिकारी तेन। राजासन यौवराज्येन इत्युक्ते किम् उक्तं भवत्? मम मनसि एवं सूचयति राज्ञ आसनस्य यः अधिकारी सः सौराज्य तेन। तर्हि प्रायः युवराजः इति वदामः खलु? अस्तु। युवराजः इति श्रुतं वा भवता? युवराजः। तर्हि यौवराज्यम् इत्युक्ते युवराजस्य भावः। ओके, सो दिस इज तृतीया एकवचन, नॉट सत्यम्। आमामां, तृतीया एकवचनं तु अस्ति एव। तर्हि कस्य तृतीया एकवचनं? यौवराज्यम् इति रूपं किं सूचयति? युवराजस्य भावः। यथा मनुष्यः अस्ति चेत् मानुष्यं, देवत्वं। सत्यं। देव अस्ति चेत् तत्र त्वं नास्ति, यम् इति प्रत्ययः भिन्नः अस्ति। देवः अस्ति चेत् दैव्यं भवेत्। दैव्यं। तथा अत्र युवराजः तस्य भावः यौवराज्यं। तर्हि यौवराज्येन इति तृतीया एकवचनरूपं। सत्यं। तृतीया विभक्त्यन्तः। संयोक्तुं स्थापितुं ऐच्छत् स्पृह्यत् प्रीत्या प्रेमेण महीपतिः प्रेमेण महीपतिः राजा। प्रेमेण न भवति, प्रेम्णा। प्रेम इति नपुंसकलिङ्गपदं। कर्मवत्, कर्मणा प्रेम्णा भवति अत्र। तर्हि अत्र महीपतिः राजा। यत्र एकः विषयः वदामि। अत्र यौवराज्यम् इति पदमस्ति। तर्हि समस्तपदमपि नास्ति, तस्य प्रकारः अस्ति तद्धितान्तपदानि इति। तस्य विषये अग्रे कदाचित् पठिष्यामः। तर्हि एतादृशानि पदानि बहूनि वर्तन्ते अस्माकं भाषायां। तस्य प्रामुख्य उदाहरणानि सन्ति। दशरथः राजा, तस्य पुत्रः कः? दाशरथिः। वसुदेवः पिता, तस्य पुत्रः कः? वासुदेवः। तर्हि वसुदेवस्य पुत्रः वासुदेवः। अत्र कीदृशं परिवर्तनं जातं चिन्तयामः एकवारम्। अत्र न कश्चन प्रत्ययः खलु, अत्र न कोऽपि उपसर्गः, न कश्चन प्रत्ययः, न अन्यस्य कस्यचित् सुबन्तपदस्य अपि मेलनं, समसनमपि नास्ति, समस्तपदमपि नास्ति। तर्हि कीदृशी एषा प्रक्रिया इति चिन्तनं
अवगतं वा? वसुदेव इत्यस्य वासुदेवः इति वसुदेवस्य पुत्रः इति अर्थः वयं जानीमः। तर्हि वासुदेवः अथवा दाशरथिः एतादृशानि बहूनि पदानि सन्ति अस्माकं भाषायां। तादृशानां पदानां व्युत्पत्तिः कथम् इति प्रश्नः उदेति चेत् तत्र न कश्चन प्रत्ययः, न कश्चन उपसर्गः, न कस्यचित् अन्यस्य न केनचित् अन्येन पदेन मेलनमपि समसनमपि नास्ति। तर्हि एतादृशी प्रक्रिया तद्धित प्रत्ययान्तेन भवति इति चिन्तयामः। तत्रापि प्रत्ययाः भवन्ति, किन्तु प्रायः तद्धितान्ताः इति वदामः। दशरथस्य पुत्रः दाशरथिः, वसुदेवस्य वासुदेवः। तथैव कस्यचित् भावः अस्ति, युवराजः। तर्हि युवराजः, तस्य भावः इत्युक्ते किं? चिन्तयतु, कश्चन जनः अस्ति, तस्मिन् यौवराज्यम् अस्ति इत्युक्ते सः तं भावं धारयति, यौवराज्यं सः धारयति। चिन्तयन्तु, कस्यचित् राज्ञः 4 पुत्राः सन्ति, तेषु एकमेव युवराजः अस्ति इति चिन्तयतु। तर्हि यौवराज्यं कस्मिन् अस्ति? एकस्मिन् एव पुत्रे अस्ति। तर्हि युवराजस्य भावः यौवराज्यम् इत्यपि रूपं, तदपि तद्धितान्तरूपं। तद्धित इति विषयः अस्ति, तस्य विषये पाणिनीय अष्टाध्याय्यां तु प्रायः अध्यायद्वयं वा प्रायः अध्यायत्रयम् एतस्मिन् विषये एव सन्ति, तत्र अस्ति। तत्र तस्य विषये अग्रे द्रक्ष्यामः। इदानीं तु तदेव जानन्तु, यथा अन्ये प्रत्ययाः सन्ति तथैव तद्धितान्ताः इत्यपि विषयः। तस्य यत्र कुत्रापि कश्चन किञ्चित् पदम् आगच्छति चेत् वयम् अवलोकनं कर्तुं शक्नुमः। एतत् तद्धितान्तपदम् इत्येव दृष्ट्वा अवलोकयित्वा अग्रे सर्तुं शक्नुमः। यथा कुन्ती कौन्तेय। सत्यं, कुन्तेः पुत्रः कौन्तेयः। उत्तमम्। अस्तु। आकांक्षा अस्ति, क्रियापद अस्ति ऐच्छत्। कः ऐच्छत्? दशरथः ऐच्छत्। कीदृशः दशरथः? महीपतिः दशरथः। महीपतिः दशरथः किम् ऐच्छत्? महीपतिः दशरथः प्रियं ज्येष्ठं सुतं रामं यौराज्येन संयोक्तुम् ऐच्छत्। महीपतिः दशरथः प्रियं ज्येष्ठं सुतं रामं केन कारणेन यौराज्येन संयोक्तुम् ऐच्छत्? महीपतिः दशरथः प्रकृति प्रियकाम्ययाः प्रियं ज्येष्ठं सुतं रामं यौराज्येन संयोक्तुम् ऐच्छत्। महीपतिः दशरथः कीदृशः रामं प्रकृति प्रियकाम्ययाः यौराज्येन संयोक्तुम् ऐच्छत्? So कीदृशः रामं? महीपति दशरथः प्रकृति प्रिय काम्यया प्रियं ज्येष्ठं सुतं सत्यपराक्रमं प्रकृतीनां हिते युक्तं तमेव गुणसम्पन्नं रामं यौराज्येन संयोक्तुम् ऐच्छत्। उत्तमम्। इति अन्वयः अस्ति। अन्वयः किं भवति? अन्ततो गत्वा महीपतिः दशरथः प्रकृति प्रियकाम्यया अस्तु प्रियं ज्येष्ठं सुतं सत्यपराक्रमं प्रकृतिना हितैः युक्तम् अनन्तरं ज्येष्ठगुणैः युक्तं। कुत्र अस्ति? ज्येष्ठगुणैः युक्तम् इति अस्ति खलु महोदय? गुणैः युक्तम् इत्यस्य अभावः दृश्यते भवतः अन्वयवाक्ये। श्लोके यदि उपरितनभागे भवान् पश्यति चेत् तत्र ज्येष्ठं सुतम् इति नास्ति, ज्येष्ठगुणैः युक्तम्। श्लोके साक्षात् विंशे श्लोके ज्येष्ठगुणैः युक्तम् इत्यस्ति।
उपरितनभागे एकवारं गच्छतु कृपया, श्लोकः यत्र अस्ति तत्र स्क्रोल अप प्लीज। Not moving. नॉट अस्तु अस्तु Frozen. Okay. हाँ उपरि भागे. हाँ वेरी हाँ श्लोक आम तत्र ज्येष्ठं श्रेष्ठगुणैः युक्तम् अस्ति खलु। खलु right. अत्र श्रेष्ठगुणैः युक्तम् अस्ति भवतः पाठान्तरे, मम पुरतः ज्येष्ठगुणे अस्ति। अस्तु अस्तु महोदय, मम एव द्वे अपि समीचीने। तर्हि इदानीं किं भवति अन्वयवाक्ये? I think there is a different reading that I have here. हाँ तर्हि श्रेष्ठगुणैः कुत्र अस्ति अत्र? हाँ भवान् तदपि तत्र न गृहीतवान्। I took with the sutam, Jeshtam sutam. Jeshtam sutam is okay, but Shreshta That got dropped. that got deleted. So Shreshta Gunaihi Yuktam, that one adjective got dropped. Drop. Yes. We can add that also. Shamitam. Yes, my dosh. Astu astu. Shreshta Gunaihi Yuktam, Jeshtam Sutam, Gramam, Prakriti Priya Kamya, Prityapi na drashyate atra. Your accounting is not tallying. Very poor. P&L statement is not matching. Yeah. Very poor accountant. अस्तु तर्हि प्रत्येकस्य पदस्य अत्र समावेशनं भवतु। आम् अन्वयवाक्ये यानि पदानि न सन्ति तानि अपि आवश्यकं चेत् कदाचित् अस्माभिः तत्र स्थापितव्यानि। यथा क्रियापदं नास्ति चेत् अध्यरतं किमपि क्रियापदम् आनेतुं शक्नुमः, किन्तु श्लोके साक्षात् यानि पदानि दृश्यन्ते तानि सर्वाणि अत्र अवश्यम् उपयुक्तानि। अस्तु अस्तु अग्रे तात्पर्यं राजा दशरथः प्रजानां हितस्य प्रयोजनेन सुहृदम् अग्रजं पुत्रं सत्यं शौर्यं च सम्पन्नं प्रजानां लाभैः निरतं तमेव गुणेषु पूरितं रामं राजासनस्य पदे स्थापितुम् अस्पृह्यत्। अस्तु तत्र राजा दशरथः प्रजानां हितस्य प्रयोजनेन सुहृदम् अग्रजं पुत्रं सत्यं शौर्यं च सम्पन्नं। कथं तत्र दोषः खलु? सत्यं शौर्यं च सम्पन्नं कथं वदामः तत्र? सम्पन्नम् इति उत्तमं, तर्हि कया सम्पन्नम् इति प्रष्टुं शक्नुमः। तत्र सत्येन शौर्येण च सम्पन्नम्। अनन्तरं प्रजानां लाभैः निरतम् इत्युक्ते किं? लाभैः निरतं न भवति खलु, प्रजानां लाभाय निरतम्। अस्तु प्रयोजनं किम् अस्ति? निरतमपि भवितुं शक्यते वा महोदय? लाभे निरतमपि भवितुं शक्यते। आम्, कुत्र निरतं? प्रजानां लाभे निरतं। सत्यं। तथैव तमेवं गुणेषु पूरितम्। आम्, तम् एवं गुणेषु एवं गुणैः पूरितं तदपि कर्तुं शक्नुमः। तत्र पू इति दीर्घः भवतु। तम् एवं गुणैः पूरितं। गुणेषु न, पूरितम् इत्युक्ते सम्पन्नः, filled with, filled by। तृतीया एव। रामं राजासनस्य पदे स्थापितुम् अस्पृह्यत। अस्तु उत्तमम्। तर्हि स्पृह्यते इति कीदृशं रूपं? स्पृह धातु वा? स्पृह धातोः आत्मनेपदी धातुः वा परस्मैपदी धातुः? अथवा स्पृह्यति इति अस्ति वा? दिवादिगणस्य वा? अथवा स्पृह्यते इति भवति वा इति मम चिन्तनं। पश्यतु कोऽपि, अष्टाध्याय्यां द्रष्टुं शक्नुमः।
अष्टाध्यायी.com एक मध्ये वा? निमिषं हा, स्पृह्यति स्पृह्यति अस्ति वा स्पृह्यते इति भवति? अन्ये अपि पश्यन्ति वा न वा? पश्यामः। अष्टाध्याय्यां स्पृह धातुः। स्पृह धातुः उभयपदी धातुः। उभयपदी धातुः चुरादिगणस्य स्पृहयति इति भवति उभयपदी। आम्, तर्हि तस्य अस्पृह्यत भवति वा? लङ्लकारो इति अस्ति। सत्यं। तर्हि अस्पृहयत इत्यपि समीचीनं, यथा भवान् युबि महोदयेन यथा लिखितम् अस्ति तत् समीचीनमेव। अस्पृहयत इति परस्मैपदी रूपम्। लङ्लकार सत्यम्। अस्पृहयत्येव भवितुं शक्यते खलु, परस्मैपदी। आत्मने अस्ति चेत् आत्मनेपदी न, परस्मैपदी अस्पृहयत् इति आत्मनेपदी अस्पृहयत्। सत्यं। युबि महोदयेन यत् लिखितं तत्तु परस्मैपदम्। आमां स्पष्टं वा? आमाम्। अस्तु, उत्तमं। तर्हि अत्र तात्पर्यवाक्ये ये दोषाः तान् निवारयतु कृपया। अग्रे व्याकरणम् अस्ति। सन्धि गुणसम्पन्नं रामम् इति मोऽनुस्वारसन्धि अस्ति। रामं सत्यप्रकारमं पराक्रमं मोऽनुस्वार एव। ज्येष्ठं श्रेष्ठगुणैर्युक्तं। तत्र उट्टङ्कनदोषः महोदय। तत्र उट्टङ्कनदोषः, तत्र शकारः तत्र मध्ये एक अन्यः अकारः अपि दृश्यते, तत् मा भवतु। ज्येष्ठम् इति लिखितं भवता। ज्येष्ठम् इति भवति। अर्धशकार। सत्यं। शकारः पूर्ण एव अस्ति, अकारः नास्ति। अस्तु महोदय, अस्तु। श्रेष्ठगुणैर्युक्तम्। अस्तु। अनन्तरं विसर्गसन्धि रेफ। कुत्र? विसर्ग गुणैः। सत्यं। किन्तु सः सन्धिः समस्तपदनिर्माणावसरे श्रेष्ठगुणैः युक्त, नो चेत् वाक्यपि भवति। अस्तु अस्तु अस्तु, सत्यं सत्यं, वाक्यस्तरे एव भवति। उत्तमं। रेफ। अग्रे युक्तं। यदि समस्तपदं भवति चेत् श्रेष्ठगुणयुक्तम् इत्येव भवति, श्रेष्ठगुणैः युक्तं न भवति। अस्तु, एक पदम् अस्ति समस्तपदं। समस्तपदं यदा भवति तत्र प्रथमा विभक्तिरूपमेव दृश्यते। श्रेष्ठगुणैः युक्तं श्रेष्ठगुणयुक्तम् इति समस्तपदम्। अवगतं वा? श्रेष्ठगुणैः युक्तम् इति पदद्वयं। तस्य यदि समसनं कुर्मः चेत् किं भवति? श्रेष्ठगुणयुक्तम् इति एकमेव पदम्। समासावसरे विभक्तिप्रत्ययानां लोपः भवति। अस्तु। अग्रे प्रियं दशरथः। मोऽनुस्वारः। दशरथः सुतं विसर्गसन्धि सकारः। प्रकृतीनां हितैर्युक्तं। प्रकृतीनां हितैः मोऽनुस्वार। हितैर्युक्तं हितैः युक्तं विसर्गसन्धि रेफ। उत्तमं। तर्हि अत्र बहुषु स्थानेषु मोनुस्वारः इत्यस्य प्रसक्तिः। उत्तमं महोदय, मोनुस्वारः तु सूत्रमेव।
यदि आम् सन्धिनाम लिखति चेत् अनुस्वार अनुस्वारसन्धि इति एव लेखनीयं किल? सत्यं सत्यम् आमामाम् अनुस्वार अत्र महोदयेन कुत्रचित् सूत्रस्य साक्षात् लेखनं कुत्रचित् सन्धेः नाम इत्येव लिखितमस्ति। अवगतं वा युबि महोदय? महोदय किञ्चित् सन्देहः अस्ति, तेन कारणेन पूर्णं तर्हि यावत् शक्यं सूत्राणि एव लिखन्तु। अस्तु। वयं सर्वे सूत्राणि जानीमः खलु, तस्मात् कारणात् विसर्गसन्धिः रेफः इत्यस्य स्थाने यथा अस्माभिः चिन्तितम् अस्ति तथा सूत्राणि लिखन्तु। अस्तु महोदय, that's why I didn't write. I wanted to discuss it in the class whether we can take a shortcut here. अस्तु अस्तु स्पष्टम्। It did work. अग्रे समास विषये अपि किञ्चित् क्लेशः भवति मम अत्र डिस्कस् इफ् यु केन् विवरणम्। अत्र तत्पुरुषसमासः सत्यम्। एवं गुणैः सम्पन्नः। सम्पन्नः इत्यत्र तृतीयाविभक्तिः आगच्छति। गुणैः सम्पन्नः, एवं गुणैः सम्पन्नः गुणेषु सम्पन्नः इत्यस्य स्थाने गुणैः सम्पन्नः इति चिन्तयतु। तृतीय तत्पुरुषः। यत्र भवान् गुणेषु इति लिखितवान् खलु, तस्य स्थाने गुणैः इति चिन्तयतु। सम्पन्नः इस् एंडोव्ड वित्। Yes, with always, not within. सत्यं। तर्हि गुणैः सम्पन्नः तत्पुरुषः, तृतीया तत्पुरुषः। किमर्थं तृतीया? गुणैः इति भवति। पराक्रमं सत्यं पराक्रमं यस्य सः बहुव्रीहि समास तम्। पराक्रमः यस्य सः। पराक्रमः इति पुल्लिङ्गपद शब्दः, तस्मात् कारणात् पराक्रमः इत्यस्य विशेषणं सत्यः विशेषणविशेष्यभावेन तस्यापि पुल्लिङ्गरूपम्। तर्हि परिवर्तनं किं भवति? सत्यः पराक्रमः यस्य सः। सत्यपराक्रमः बहुव्रीहिः समासः। स्पष्टं वा? स्पष्टं भवति, स्पष्टं। Whatever visheshya is, you go with that, right? Visheshanam goes with visheshya. श्रेष्ठ गुणैः श्रेष्ठाः गुणाः यस्य सः तैः। तथा न। अत्र श्रेष्ठगुणः इति श्रेष्ठगुणाः इति एकमेव पदम्। तत्र गुणः इति मुख्यपदं, श्रेष्ठ इति तस्य विशेषणं। तर्हि अत्र कः समासः? श्रेष्ठगुणः। अत्र बहुव्रीहि तु नास्ति, गुणस्य एव अत्र प्राधान्यं खलु। कीदृशः गुणः? श्रेष्ठगुणः। तत्पुरुषः उत्तरपदार्थप्राधान्यात् वा? उत्तरपदप्राधान्यात् गुणस्य एव प्राधान्यम् अस्ति। प्रायः तत्पुरुषः भवेत्। दृष्ट्वा वदामि इत्यस्य विषये। किन्तु बहुव्रीहि तु न भवति। किमर्थं बहुव्रीहि नास्ति? अन्यपदार्थप्राधान्यं नास्ति खलु। प्राधान्यः नास्ति। अस्तु अग्रे प्रकृति प्रियकाम्यया। प्रकृति प्रियस्य काम्या यः स तेन। अस्तु अस्तु। अत्र किं भवति? वदतु अन्यः कश्चन। प्रकृतीनां काम्यया। प्रकृतीनां अत्र समासस्य स्तरद्वयं द्विवारं समसनं भवति। अत्र डबल कंपाउंड। प्रथमं किं भवति? प्रकृतिप्रियम्। अनन्तरं प्रकृतिप्रियस्य इच्छा प्रकृतिप्रियकाम्या। काम्या इत्युक्ते इच्छा।
काम्या इत्युक्ते इच्छा। कस्य इच्छा? प्रकृतिप्रियस्य इच्छा। तर्हि प्रकृतिप्रियम् इति प्रथमं समस्तपदम्। अवगतं? तर्हि प्रकृतिप्रियस्य इच्छा प्रकृतिप्रियकाम्या इति एकम्। अनन्तरं प्रकृतीनां प्रियं प्रकृतिप्रियं तत्पुरुषसमासः। प्रकृतीनां प्रियं प्रकृतीनां प्रियम् इत्युक्ते जनानां प्रियं प्रकृतिप्रियं तत्पुरुषसमासः। जनानां प्रियं यत्किमपि अस्ति तत् कर्तुम् इच्छा इति इत्यस्य पदस्य अर्थः। अत्र तृतीयविभक्ति अस्ति खलु प्रकृतिप्रियकाम्यया। तर्हि तृतीयविभक्तेः चिन्ता मा भवतु। प्रथमाविभक्तिरूपमेव द्रक्ष्यामः चेत् किं भवति तत्पदं? प्रकृतिप्रियकाम्या। स्पष्टं? प्रकृतिप्रियकाम्या इत्युक्ते तस्य अर्थः कः? प्रकृति इत्युक्ते प्रजा इति वयं जानीमः। प्रिय इत्युक्ते यत्किमपि इष्टम् अस्ति। प्रजानां मनसि या कापि इच्छा भवतु सा एव ममपि इच्छा इति चिन्तयति सः रामः। मम जनानां या इच्छा सा एव ममपि इच्छा। तर्हि अहं किं कर्तुम् इच्छामि? मम जनानां प्रियं यदस्ति तदेव अहं कर्तुम् इच्छामि। तर्हि इच्छा कस्य अस्ति अत्र? प्रकृतिप्रियस्य इच्छा। तर्हि अत्र समसनं द्विवारं भवति। प्रकृतिप्रियम् इति प्रथमं। प्रकृतिप्रियम् इत्युक्ते किं? प्रकृतीनां प्रियं प्रकृतिप्रियं षष्ठी तत्पुरुषः। तस्य इच्छा प्रकृतिप्रिय काम्या। स्पष्टं? स्पष्टं। डबल तत्पुरुष। आम्। प्रथमं षष्ठी अनन्तरं षष्ठी एव। षष्ठी। तर्हि महीपतिः महीपतिः महेः पतिः। आम्, षष्ठी तत्पुरुषे एव। आम्। मह्या किमर्थं? षष्ठ्यन्तं मही इत्यस्य मह्या भवति वा? नदीवत् अस्ति वा मही इति? नदीवत्। अस्तु अस्तु। तर्हि मह्यात् मह्याः मह्याः। षष्ठी अस्ति चेत् विसर्गः अपि स्थापनीयं खलु? अस्तु। अग्रे अनुष्टुप् छन्दः अस्ति। आमाम्, अस्तु, उत्तमं। सर्वेषां कोष्टकानि बहु सुन्दराणि इदानीं। लघुगुरुत्वं लिखितमस्ति। भवान् केवलं 5-6 सप्तमे स्थाने किं भवति इत्यस्य चिन्तनं कृतवान्। शार्ट्कट्। अस्तु। उत्तमं, बहु उत्तमम्। अन्यत् किमपि? अन्येषां प्रश्नः यूबी महोदयं प्रति अस्ति वा, सन्ति वा? नास्ति चेत् अग्रे सरेम। कस्य क्रमः अग्रे? मम क्रमः महोदय। अस्तु, तर्हि भवती एव कृपया स्क्रीन् शेर् करोतु। यूबी महोदय, किं कर्तव्यं? भवती एव स्क्रीन् शेर् करोतु। नो, स्टॉप शेयरिंग। यूबी स्टॉप महोदय, शेयरिंग आवश्यकमस्ति वा? अस्तु। या डन। स्टॉप शेयरिंग इति आवश्यकं नास्ति। यदि नास्ति इति मन्ये। नास्ति, आवश्यकं नास्ति। पोलैट्ली शी इस् आस्किंग। तस्याभिषेकसंभारान् दृष्ट्वा भार्याथ कैकयी पूर्वं दत्तवरा देवी वरमेणं मयाचत विवासनं च रामस्य भरतस्याभिषेचनम्। पदच्छेदः। तस्य अभिषेकसंभारान् दृष्ट्वा भार्या अथ कैकयी
पूर्वं दत्तवरा देवी वरम् एनम् अयाचत विवासनं च रामस्य भरतस्य अभिषेचनम्। उत्तमम्। पदपरिचयः पदार्थः च तस्य तद् दकारान्त सर्वनामपद पुल्लिङ्ग षष्ठी एकवचनम्। पदार्थः अत्र रामस्य इति अस्ति, तस्य रामस्य। अभिषेकसंभारान् समस्तपदम् अकारान्त पुल्लिङ्ग द्वितीया बहुवचनम्। अभिषेकसमायोगान् दृष्ट्वा त्वा प्रत्ययः अवलोक्य भार्या आकारान्त स्त्रीलिंग प्रथम एकवचनं पत्नी अथ अव्ययपदं पश्चात् पदार्थः कैकयी ईकारान्त स्त्रीलिंग प्रथम एकवचनं केकय राजपुत्री एतदपि तद्धित प्रत्यय वा महोदय? सत्यं सत्यं, बहु उत्तम उदाहरणम्। केकय राजपुत्री। पूर्वं अकारान्त नपुंसकलिंग द्वितीया एकवचनं पुरातनकाले। दत्तवरा समस्तपदं आकारान्त स्त्रीलिंग प्रथम एकवचनं। लब्धा वरा देवी ईकारान्त स्त्रीलिंग प्रथम एकवचनं देवी। वरम् अकारान्त पुल्लिंग द्वितीया एकवचनम्। एनम् एतद् दकारान्त सर्वनामपदं द्वितीया एकवचनम्। अत्र एनम् इति दशरथं सूचयति। अयाचत क्रियापदं लङ्लकार प्रथमपुरुष एकवचनं। प्रार्थितवती अयाचत। विवासनम् अकारान्त नपुंसकलिंग द्वितीया एकवचनं निराकरणम्। अभिषेचनम् अकारान्त नपुंसकलिंग द्वितीया एकवचनं पट्टाभिषेकम्। आकांक्षा अयाचत इति क्रिया। विवासनम् इत्युक्ते निर्वासनम् इति दत्तमस्ति, एक्सैल्। आम्, निराकरणम् अपि तथैव सूचयति किल? आमामां, निराकरणम् इत्यपि सूचयति, किन्तु निराकरणम् इत्यस्य अन्ये अपि अर्थाः भवेत्। निराकरणम् इत्युक्ते डिनै अस्ति, नेगेशन्, डिनायल् इति। आम् आम्, अत्र वस् धातुः वसनं वसति इति, अहम् अत्र वसामि, तत्र तथा। वनवासं सत्यं, तर्हि अत्र अस्य अत्र वासः मा भवतु, तस्य निर्वासः भवतु, निर्वासनम् इत्यर्थः। पर्यायपदं किम् अस्ति महोदय? निर्वासनम् इति दत्तमस्ति। निर्वासनं, निर्वासनं। किमर्थं निर्वासनं न निर्वसनं? वसनं मास्तु। एक अन्य comment. अयाचत it is भूत लङ् लकार, तथा एव तस्य अर्थ एव भूतकाले दत्तं। पर्यायपदं वा प्रार्थितवती वा अप्रार्थयत्? सम्यक् वा? अप्रार्थयत्? यस्, अप्रार्थयत्। अस्तु। प्रार्थितवती, आमामां, तिक्तवतु रूपम् अस्ति। अस्तु, तवतु तदपि भूतकालमेव सूचयति, किन्तु क्रियापदं नास्ति। क्रियापदं नास्ति। Sorry, nitpicking. We should. आकांक्षा अयाचत, का अयाचत, भार्या अयाचत, का भार्या अयाचत, कैकयी भार्या अयाचत। सा किम् अयाचत? सा रामस्य विवासनं भरतस्य अभिषेचनं च एनं वरम् अयाचत। कीदृशी सा एनं वरम् अयाचत? पूर्वं दत्तवरा सा देवी एनं वरम् अयाचत।
सा एनं वरं किं दृष्ट्वा अयाचत सा एनं वरं तस्य अत्र रामस्य अभिषेकसंभारान् दृष्ट्वा अयाचत वरं वा वरे वा महोदय अत्र द्वयं किल वरद्वयं रामस्य विवासनं भरतस्य अभिषेचनम् इति वरद्वयं पैकेज अस्ति खलु श्लोके वरद्वयम् इति किमपि न दत्तं परन्तु वरमेव पूर्वं दत्तवरा देवी वरमेनम् अयाचत इत्येव तत्र पैकेज एव buy one get one free भवत्याः प्रश्नः उत्तमः प्रायः कथायां वरत्रयम् आसीत् खलु वरत्रयम् आसीत् अस्तु किन्तु अत्र वरमेव इति उक्तमस्ति अन्वयः अन्वयः किम् अथ तस्य अभिषेकसंभारान् दृष्ट्वा पूर्वं दत्तवरा भार्या देवी कैकेयी रामस्य विवासनं भरतस्य अभिषेचनं च एनं वरम् अयाचत भरतस्य उट्टङ्कणदोषः अस्ति भरत आमाम् तस्य अभिषेकसंभारान् दृष्ट्वा पूर्वं दत्तवरा भार्या देवी कैकेयी रामस्य विवासनं भरतस्य अभिषेचनं च एनं वरम् अयाचत एनम् इति श्लोके अस्ति वा साक्षात् अत्र पदच्छेदः कुर्मः चेत् वरमेनम् अयाचत पूर्वं दत्तवरा देवी वरमेनम् अयाचत सत्यं तर्हि पूर्वमिति अत्र अव्ययपदं वा द्वितीयान्तं रूपम् अत्र द्वितीयान्तरूपमेव दत्तवती महोदय कथं वा द्वितीयान्तम् इति पश्यतु अन्वयवाक्ये वरम् अयाचत किल पूर्वं वरम् अयाचत किं याचत द्वितीया विभक्ति एव भवितुम् अर्हति किल एनं वरम् अयाचत इति स्पष्टम् अन्वयवाक्ये पश्यतु एकवारम् अधोभागे अन्वयवाक्ये तत्र पश्यतु पूर्वं कुत्र आगच्छति वरस्य विषये नास्ति खलु दृष्ट्वा पूर्वं दत्तवरा भार्या देवी कैकेयी तर्हि कथं वा द्वितीयान्तं पूर्वा दत्तवरा इति तत्र भवन् यदि विशेषणमस्ति चेत् एव किन्तु पूर्वमिति अव्ययपदं खलु परं पूर्वं परं पूर्वम् तादृशम् अत्र श्लोके एव अत्र पदपरिचयः समये अपि दोषः वा पूर्वं तदेव मम चिन्तनं पूर्वमिति दत्तवरा केवलम् अव्ययपदम् इत्येव चिन्तयामः वा वरस्य विषये इति यदि उपपद विभक्ति समये वयं पठितवत्यः किल पूर्वं परं पञ्चमी विभक्त्या षष्ठी विभक्त्या भीमस्य परः अर्जुनः एनम् इति सूचयति चेत् एनं वरम् इति अस्ति खलु अन्वयवाक्ये तत्र एनं वरम् एनम् एव दत्तवान् पूर्वं किन्तु अन्वयवाक्ये तु तत्र नास्ति अन्वयः तस्य अन्वयवाक्ये यत् लिखितवती भवति तत्र पूर्वम् इत्यस्य अन्वयः कुत्र भवति पूर्वं दत्तवरा भार्या कदा दत्तवरा सा पूर्वं दत्तवरा तर्हि पूर्वम् इति अव्ययपदम् अव्ययपदनिर्माणार्थे अपि विभक्तयः भवति अव्ययपदनिर्धारणात् पूर्वं
प्रायः तथा चिन्तयितुं शक्नुमः। तर्हि इदानीं स्तरे तु अव्ययपदम् इत्येव चिन्तयतु, नो चेत् किमर्थं द्वितीया इति प्रश्नः उदेति खलु। अस्तु महोदय। पूर्वम् इत्युक्ते तत्र पञ्चमी विभक्ति एव उपपद विभक्ति भवति किल महोदय, तस्मात् पूर्वं। तर्हि अत्र दत्तं नास्ति खलु, कस्मात् तस्मात् इत्यस्य विषयः अपि नास्ति, अत्र पूर्वम् इत्येव उक्तमस्ति। महोदय प्रायः येनम् एव सूचयति पूर्वम् इति। न अयं वरः तस्य द्वितीयान्तम् एनं वरम्। अयं वरः तस्य प्रथमविभक्तिरूपं किं, वरम् इत्यस्य वरः। एनम् इत्यस्य प्रथमविभक्त्यन्तं रूपं किम्, अयम्। एकनिमिषं दृष्ट्वा पूर्वं दत्तवरम् इति लिखामः चेत् अन्वयः समये अभिषेकसंभारान् दृष्ट्वा पूर्वं दत्तवरम् दत्तवरा श्लोके नास्ति किल। श्लोके तथा नास्ति खलु, श्लोके तु दत्तवरा एव। दत्तवरा इति कैकेय्याः एव विशेषणम्। देव्याः भार्यायाः कैकेय्याः विशेषणं दत्तवरा। कीदृशी कैकेयी, दत्तवरा कैकेयी। कौसल्या सौमित्रा तु दत्तवरे न स्तः, केवलं कैकेयी एव दत्तवरा, तस्याः एव विशेषणम्। अस्तु, द्विवारं वरम् इति आगच्छति किल। किम्, एकनिमिषं दृष्ट्वा कैकेयी पूर्वं दत्तवरा देवी वरं येनम् अयाचत। पूर्वं दत्तवरा देवी वरमेनम् अयाचत। सत्यं। पूर्वम् अयाचत वरम् अयाचत, तत्तु स्पष्टं। यथा अन्वयवाक्ये लिखितवती भवति अयाचत क्रियापदं, तस्मात् पूर्वम् एनं वरम् अयाचत। अत्र यदि पूर्वम् एनं वरम् अयाचत इति लिखामि चेत् तत् द्वितीया विभक्ति वा भवेत्, किन्तु अयं वरः पूर्वः इति चिन्तयामः चेत् तत् कथं पूर्वः इति वरस्य विशेषणं कथं भवेत्। अयं वरः, अयम् इति सर्वनामपदं, वरः इत्यस्य विशेषणं, पूर्वः वरः इति कथं वदामः। वरः पूर्वः एतादृश वरं कदा वरं पूर्वं वरम् ओल्ड् बून् इति भवति महोदय। पूर्वं वरम् अयाचत। तर्हि एनं पूर्वं वरम् अयाचत इत्युक्ते पूर्वेण वरेण इति न भवति किल, सर्वदा पूर्वं वरमेव भवति। न, तत्र विषयः प्रायः अस्ति अयं पूर्वः वरः इति चिन्तयामः चेत् भवितुम् अर्हति। एनं पूर्वं वरम् अयाचत, तत्र द्वितीया भवेत्। आम्, तत्र एव स्थापयामि चेत् समीचीनमेव किल। सत्यं सत्यम्। अस्तु, व्याकरणविषये सन्धिः अत्र त्रिवारं सवर्णदीर्घसन्धि एव अस्ति। तस्याभिषेकसंभारान् अकः सवर्णे दीर्घः, दीर्घ इति उट्टङ्कनदोषः, सवर्ण दीर्घ न तु दीर्घः। ओ विसर्ग दीर्घ न उपरितन न करोमि महोदय, अत्र अहं किमपि लेखितुं न शक्नोमि। तस्याभिषेकसंभारान्, अत्र तस्य अभिषेक, तत्र शकारस्य शकार भवतु, शङ्करश न तु षण्मुखश। द्वितीय अस्तु। तर्हि तस्य अभिषेकसंभारान् अस्तु, सवर्णदीर्घ, अकः सवर्णे दीर्घः, उत्तमम्। भरतस्याभिषेचनं तावदेव, उत्तमम्। अभिषेचनं वा करेक्ट्। No, पूर्वे सवर्ण दीर्घ. Yeah, yes. Yeah, she got that. Yeah.
भार्या अत्र अपि सवर्णे दीर्घः एव, परन्तु किमर्थम् अत्र श्लोके बहुवारं वयं पूर्वमपि दृष्टवन्तः किल, अत्र भगवद्गीतायाम् अपि अस्तु, सन्धि तु सः एव सन्धि, अकस्सवर्णे दीर्घः, अकसर्वन् दीर्घः एव, तदेव अहं वक्तुम् इच्छामि। सत्यं सत्यम्, अत्रापि अनुग्रहचिह्न तु केवलं सूचनार्थमेव। आमां। समासविषये अभिषेकसंभारान्, अभिषेकस्य संभाराः बहुवचनमस्ति, षष्ठी तत्पुरुष। संभारः इत्युक्ते किम्? पट्टाभिषेक, सज्जीकरणं। आम्। अन्यासु भाषासु अपि अस्ति एषः शब्दः। संभारान् वा? मराठी भाषायां तो अस्ति संभार। हिंदी में भी है ना कि नहीं? नहीं, आई डोंट नो। महोदय, एकः प्रश्नः अस्ति। पृच्छतु। भगिनी, भार्यार्थे किमपि अस्ति किल? भार्याथ पूर्वरूपं भवति। तत् नास्ति भगिनी, तदेव भार्या अथ किल, अकारः सूचनार्थमेव यदि पूर्वरूप भवति तर्हि भार्ये अथ इति आगच्छति। पूर्वरूप कथं भवेत् अत्र? एङ्गी पदान्तात् पूर्वरूप खलु। सापि तावदेव सापि वदति महोदय, सा वदति यदि पूर्वरूपं भवति तर्हि भार्या इति न भवति, भार्ये किमपि भवति इति भवति। प्रश्नः कः? क्षम्यताम्। सवर्णदीर्घः न भवति, यदि सवर्णदीर्घः भवति तर्हि अवग्रहचिह्नं न आगच्छति। न तथा न, अवग्रहचिह्नस्य विषये पाणिनिना किमपि नियमाः न उक्ताः। यत्र कुत्रापि लोपः भवति तस्य सूचनार्थं सवर्णदीर्घचिह्न, क्षम्यताम्, अवग्रहचिह्नः। अत्रापि भार्या अथ प्रथम आरम्भिकस्तरे खलु, पूर्वस्मिन् सोपाने। तर्हि भार्या अथ इत्यत्र सवर्णदीर्घसन्धिं भूत्वा भार्याथ इति रूपम्। अत्र अथ इत्यत्र यः अकारः तस्य लोपः जातः, केवलं तस्य लोपं सूचनाय अत्र भार्या अवग्रहचिह्नः। शैलजा भगिनी उक्तवती किल, तदेव अहमपि वक्तुम् इच्छामि। भार्ये इति आगच्छति, न तु भार्या इति। अहं भवती यत् उक्तवती तदेव अहम् उक्तवती। अहं द्वयोः अपि प्रश्नः न अवगतवान्। अस्तु महोदय, अहं पश्यामि एकवारं। यदि भार्ये अथ अस्ति चेत् तत्रापि भार्येथ भवति इत्येव वा? तदा एव पूर्वरूपं भवति, भार्ये अथ आगच्छति चेदेव। सत्यम्, अत्र पूर्वरूप इति न वदामः। अत्र आकार अकार मेलनेन आकारः पूर्वस्य आकारस्य एव आकार अवतिष्ठति इति न अत्र। सा अपि तावदेव उक्तवती महोदय, यद् भवान् इदानीं वदति सा अपि तदेव वदति। सा उक्तवती यदा पूर्वरूपसन्धिः भवति तदा भार्याथ इति न भवति, तदा भार्येत एवं एव भवति, भवेत् इति। अस्तु, तर्हि कः वा प्रश्नः? अत्र भार्येत इति नास्ति, अत्र भार्यात, अतः अत्र पूर्वरूपसन्धिः न। प्रश्नः तदेव उक्तवती। मम प्रश्नः आसीत्, सवर्णदीर्घसन्धि यत्र आगच्छति तत्रापि अवग्रहचिह्नम् आगच्छति वा इति प्रश्नः। आगन्तुं शक्नोति। अवग्रहचिह्नस्य विषये नियमाः न सन्ति। यत्र कुत्र अकारस्य आकारस्य वा लोपः दृश्यते तत्र लिखन्ति जनाः। किन्तु किमर्थं भरतस्याभिषेचनं तत्र न आगच्छति?
तत्र लोपः प्रथमस्य अकारस्य त्रिवारम् आगच्छति भार्या अत आकारः अनन्तरम् अकारः भगवद्गीतायां श्लोकायाम् अपि अस्ति भगिनी द्विवारम् अवग्रहचिह्नम् अस्ति तर्हि न पूर्वस्मिन् उदाहरणे किं भवति अत्र अकार आकारयोः स्थाने आकारः आगतः खलु तर्हि कस्यचित् लोपः इति वक्तुं न शक्नुमः भरतस्याभिषेचनम् इत्यत्र भरतस्य इत्यत्र अकारः अभिषेचनम् इत्यत्र अकारः द्वयोः मेलनेन आकारः सत्यं तर्हि फलिते रूपे आकारः अस्ति तर्हि कस्यचित् अकारस्य लोपः इति नास्ति खलु अत्र भ्रमः तथैव अत्रापि भार्याथ अत्र किं भवति अत्र वयं यदि भार्या इति अस्ति अनन्तरम् अथ अस्ति फलितरूपे भार्याथ भवति अत्र द्वितीयस्य पदस्य प्रथमे यः अकारः तस्य लोपः इति चिन्तयितुं शक्नुमः किन्तु तथा नास्ति लोपः नास्ति अत्र न वदति वा तत्र अतएव अकारं वक्तुं न शक्नुमः भार्याथ इत्येव वक्तव्यं सन्धिः यदा किम् अस्ति यदि छन्दः कुर्मः चेत् तत्र भार्याथ वर्णत्रयमेव भार्याथ वर्णत्रयमेव उच्चारणमेव न भवति वा तस्य अवग्रहचिह्नस्य स्थाने अथवा किमपि न आगच्छति नास्ति किमपि नास्ति अत्र वर्णानां गणना करोतु भार्याथ वर्णत्रयम् अस्तु उच्चारणविषये अवग्रहचिह्नस्य किमपि नास्ति अस्तु महोदय छन्दसि उच्चारणविषये अवग्रहचिह्नः नास्ति इत्येव चिन्तयामः केवलं पठनसमये सूचनार्थमेव भार्याथ इति द्रक्ष्यामः चेत् अत्र किं भवति भार्याथ इति किं तत्र अवग्रहचिह्नः अस्ति चेत् ओहो अत्र पूर्वं केवलं प्रायः अकारः आसीत् तथा भार्याथ इति चिन्तयितुं शक्नुमः सुलभतया सौकर्यार्थमेव यथा भगवद्गीतायाम् उद्धरेदात्मनात्मानम् आत्मना आत्मानम् आत्मनात्मानं तत्र आत्मना आत्मानं तत्र केचन जनाः अवग्रहचिह्नः द्विवारं लिखन्ति आकारस्य स्थाने आकारस्य लोपः इति चिन्तयित्वा द्विवारम् अवग्रहचिह्नः लिखन्ति तत्र न कोऽपि नियमः अस्तु अस्माकं समयः जातः किम् अवशिष्यते महोदय समाप्तं महोदय समाप्तं भावार्थः अपि दत्तमस्ति दत्तवराः किं भवति वरौ यस्यै सा बहुव्रीहि दत्तौ वरौ यस्यै आम् दत्तौ वरौ किमर्थं दत्तौ वरौ किमर्थं न दत्तः वरः एकवचने पूर्वं भवती अङ्गीकृतवती तर्हि दत्तः वरः एव पैकेज अस्ति अतः एकमेव पैकेज तर्हि दत्तं वरं यस्य दत्तः वरः यस्य दत्तः वरः न वरः इति पुल्लिङ्गपदं वरा दत्तः वरः यस्यै सा दत्ता वरा यस्या सा अत्र द्वितीयान्तं भवति खलु द्वितीयान्तं वरा न विग्रहवाक्ये दत्तं वरं वा न यस्यै वरः दत्तः इति न वक्तुं शक्नोमि वा आकारान्त स्त्रीलिङ्गपदं महोदय यस्यै वरः दत्तः वरः यस्य अथवा यस्यै सः अथवा सा यस्यै वरः दत्तः वा आमां भवतु नाम आम्
वरः दत्तः यस्यै सा। अस्तु अस्तु। तर्हि तत्र सा तर्हि दत्ता भवति वा? दत्ता वरा यस्या सा। वरा न भवितुमर्हति। वरा वरः एव। वरः इत्यस्य नपुंसक स्त्रीलिङ्ग न भवति। महोदय प्रथमम् उक्तवती अहं दत्तवरा समस्तपदे। तत्तु समीचीनं। दत्तवरा किमर्थं समस्तपदे योजनीयम् अनन्तरमेव तत् दत्तवरा इति भवति। कैकेयी यत्र स्त्री तस्मात् कारणात् दत्तवरा। किन्तु विग्रहवाक्ये वरः तु पुल्लिङ्गपदः। तर्हि दत्तः वरः यस्यै सा इति भवेत्। दत्तौ वरौ अस्ति चेत् सः प्रश्नः न उदेति। दत्तौ वरौ इति द्वितीया द्विवचने प्रथमा विभक्ति द्वितीया विभक्तिरूपं समानानि। अस्तु नाम द्रक्ष्यामः। बहुरी समासे इति तु निश्चितः, तत्र न कोऽपि सन्देहः। अस्तु। अभिषेक संभारा समायोगान् विलोक्य कैकेयी पूर्वं लब्धं वरं सम्प्रति रामस्य निराकरणं भरतस्य पट्टाभिषेकं च दशरथं प्रार्थितवती। उत्तमम् उत्तमं। तत्र उट्टङ्कनदोषाः भवति, अन्यथा वाक्ये अन्यदोषाः न सन्ति। व्याकरणविषये दोषाः न सन्ति, केवलम् उट्टङ्कनदोषाः। अस्तु, बहु उत्तमम्। उत्तमः प्रश्नः अपि। अस्माकं प्रश्नानां स्तरः अपि उच्चः दृश्यते इदानीम्। उत्तमम्। अस्तु, अत्र स्थगयामः वा? अग्रिमायां कक्षायां कः किं करोति सर्वे जानन्ति वा? नो चेत् तस्य विषये अहं सुनीता भगिनी च। तस्मात् परं केन किं कर्तव्यं कृपया दृष्ट्वा प्रेषयतु सर्वेषां। 22 इदानीं न भगिनी, परिवर्तनम् अभवत्, अतः अहं सूचयिष्यामि। शैलजा महोदय, कृपया सर्वान् सूचयतु कैः किं करणीयम् अग्रे इति। अस्तु, तर्हि अत्र स्थगयामः। अन्तिमां प्रार्थनां करोतु कृपया। ॐ पूर्णमतः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। नमः सर्वेभ्यः। धन्यवादाः। पुनर्मिलामः। धन्यवादः। धन्यवादः।